ओम श्री सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः। ओम श्रीमहन् श्रीमदः गोत्रोद्भवस्य मरपण गोत्रोद्भवस्य यजमानस्यां श्रीनिवासुरु नामधेयस्य धर्मपत्नी राजेश्वरी नामधेयस्य चेतन स्वरूप नामधेयस्य शुभम नामधेयस्य कीर्तिशेष नाम लक्ष्मय्य नामधेयस्य अमरनाथ नामधेयस्य सैदुरु नामधेयस्य मुरलीधर नामधेयस्य महेश नामधेयस्य प्रभाकर रेड्डी नामधेयस्य महेश नामधेयस्य मोहन रेड्डी नामधेयस्य अल्ला चेरुवु आकाश नामधेयस्य जन्मदिन वार्षिकोत्सव पर्वदिनेन सहस्रलिंगेश्वर स्वामी देवता सन्निधिनेन संकल्पेन पूजार्थं करिष्ये। अस्माकं अन्कोण्डि सह कुटुम्बानः क्षेम स्थैर्य धैर्य विजय भय आयो आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थेन सहस्रलिंगेश्वर स्वामी देवता सन्निधिनेन संकल्पेन पूजार्थं करिष्ये। स्वामी वाరి దగ్గర అక్షంతలు వేసి పూలు పెట్టండి। ఓం శ్రీ శివాయ నమః, ఓం మహేశ్వరాయ నమః, ఓం శాంభవే నమః, ఓం పినాకినే నమః, ఓం శేషేకరాయ నమః, ఓం వామదేవాయ నమః, ఓం విరూపాక్షాయ నమః, ఓం గభర్తనే నమః, ఓం నీలలోహితాయ నమః, ఓం గట్వాంగినే నమః, ఓం శుభవిష్టాయ నమః, ఓం అంబికనాథాయ నమః, ఓం శ్రీ సహస్రలింగేశ్వర స్వామియే నమః। धूपमांग्रापयामे वनस्पतिरथोपगन्धाढ्योतमः आग्रह्य सर्वदेवानां धूपोऽयं प्रतिगृह्यतः सहस्रलिंगेश्वराय नमः। सुगन्धपरिमलः धूपमांग्रापयामे अतः फलनैवेद्य निवेदयामि। ओम भूर्भुवस्वः तत्सर्ववितुर्वरेण्यं भर्गो देवस्य धीमहि यो यो न प्रचोदयात्। सहस्रलिंगेश्वराय नमः। फलनैवेद्य निवेदयामि। तदांगत्वेन कर्पूरमङ्गलः नीराजनम्। ओम घरेभ्यः घरेभ्यः घर घरेभ्यः सर्वेभ्यः सर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः सहस्रलिंगेश्वर स्वामिये नमः। मंगल नीराजनंद्र शुद्ध आचमनीयं समर्पयामि। जय भोलो सहस्रलिंगेश्वर स्वामी देवता भगवान की। स्वरशस्यतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठते। सहस्रलिंगेश्वर स्वामी अनुग्रह प्रसाद सिद्धिरस्तु मनोवंचः फल सिद्धिरस्तु।